नीढुष्टमादिचेषुवते च ओम न कर्मणा न प्रजया धनेन त्यागे नैगे अमृतत्वमानसहु परेण नागन्निहितं गुहायां विभ्राजये तद्यदयो विसन्ते वेदान्त विज्ञान सुनिश्चितार्थाः संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके दुपरान्तकाले परानुतात् परिमुच्यन्ति सर्वे बह्रं विपेपं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसद्गुस्थं तत्रापि सहस्रं गगनं विशोकं तस्मिन् इदं तस्तदुपासितव्यं श्री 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 भारती महास्वामिनी वारिकी जय बोलो पवनसुत हनुमान की Honey? ओम विश्वेमन्यो वीरभद्रसायका सह वोजः पुष्यति विश्वामानुषको साह्यामदासमार्जन्तया युधा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासा देवो मन्युर्होता वरुणो जातवेदाः मन्युर्मिसायेण देवानुशीर्याः पाहिनो मन्योतपासाद्दोषाः संतृष्टं धनाभजं समाकृतामस्मभ्यं दत्तां वरुणश्च मन्युः प्रियं दधानाहुताजेषु तत्र बह्पराजितासो अपनिलायन्तां धन्वानागात् धन्वानाजिञ्जायेम धन्वानात् तीव्रा समदोजयेम धनुष्यद्रोर्वकामं क्रोणोति धन्वाना सर्वाः प्रदशोजयेम ॐ नमस्ते रुद्रमन्यम उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इष शिवतमा शिवं बभोवदे नमः शिवासनव्याजातपतयानो रुद्रमुदया याते रुद्रशिवातनोरघोरापापकाशिनी तयानस्तुरुवासन्तमया गिरिसन्धापिचाकसीः यामिषङ्गिरिसन्तहस्ते विमर्हस्तवे शिवाङ्गिरत्रताङ्गुरुमाहिगुंसेः पुरुषं जगतो शिवेन वदसा त्वा गिरिसाक्षावदामसि यथा नः सर्वविद्यगदक्ष्मपुं सुमना असतु अभ्यवोदतु भक्ता प्रथमो दैव्यो विशतु अहीकुः सर्वान् सम्भजन् सर्वाश्च जातु धान्यः असो यस्ताम्रो अरुणमुदभद्रुस्व मङ्गलः ये देवागुं रुद्रा अभितो दिक्षुश्रिता सहस्रहो वै साकं हेण जीमहे असो यो वसत्पतिनीलग्रीवो विलोहितः उदैनं गोवादृषन्नदृषन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृगजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वरस्तु भयोरात्रियोर्ज्याम् यास्य देहस्थैः पनाता भगवोमुप अवदत्यधनुस्तकं सहस्राक्षसते शुभे निषेद्यसल्यानां मुखासिको नः सुबला भव विद्यन्धनः कपर्दितो विसंयो बाणवाकुम् उप अनेसन्नस्य शुभ आभुरस्य निषङ्गे